Please like and subscribe to Nisha's Classics and press the bell icon. ॐ नमो भगवते वासुदेवाय नमः। अथ श्रीपुरुषोत्तम कवचं ऋषयौचु अथ नाम्नां सहस्राख्यं वद स्तोत्रं महामुने। यस्याभ्यसनतः सद्य प्रीयते पुरुषोत्तमः। श्रीशाण्डिल्य उवाच पुरा कृतयुगे देव सविता सुषुवे सुतां यमुने तेचि विख्यातां देवतां चेशुचिष्मतिं पप्रच्छ पितरं सा च कः परो वा परो यतः कथं प्राप्यो भवेदेश ततः प्राह पिता सुतां तपसा ब्रह्मणा पूर्वं जगत्सृष्टमिति श्रुतं तपसा भवती देवं स्वयं विज्ञातुमर्हति सा कलिन्दगिरिं प्राप्य तपश्चक्रे सुदारुणं ध्यायन्ती रमणं देवं ब्राह्मकल्पमनीनयत् तत्प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरौ तत्र वेणुनादं चकारसः तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा तस्यै प्रसन्नो भगवान् नवकञ्जमयीं स्रजं सारूप्यं च ददौ प्राह प्रिया भव सुभक्तितः इदं नाम्नां सहस्रं मे पठयेन विबुध्यसे मम लोके सरिद्रूपे दिव्यरूपे प्रविश्यताम् अस्मिंश्च ते द्रवेकान्ते मज्जतां भुक्तिमुक्तयः भविष्यन्ति वशीभूता भक्तिर्मेन च त्वां विना दत्त्वा सहस्रनामाख्यं स्तोत्रं सख्ये हरिर्ययो विवस्वन्तमनुज्ञाप्य सागता हरिणा सह इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद्विवस्वतः पुण्यं स्वस्त्ययनं भव्यमायुष्यं हरिभक्तिदम् पाठादस्य प्रजायन्ते पुण्याकामा मनोगताः पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीविनः भाग्यवन्तः सुकृतीनः पितृभक्ता हरे प्रियाः कान्ता भवन्ति सत्कान्ता दान्ताश्चापि पतिव्रताः चतुर्दश महारत्नभोक्ता भवति पाठकृत् महारोगैर्विमुच्यते दारुणैर्बन्धनैरपि शत्रुभिश्च विषयशस्त्रे कृत्याभिश्च ग्रहैरपि भूतैप्रेतैश्च रक्षोभिर्वह्नि वायुमहाभये मुच्यते वारिधौ मज्जन्त्रायते चापरान्नपि स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षे महामारिभये चान्यभये वाताशने भये गतं राज्यं गतां लक्ष्मीं रुद्धां वा दारुणैर्जनैः साम्राज्यलक्ष्मीमाप्नोति किमन्यत कथयामि भो दारिद्र्यान्मुच्यते सोऽथ कुबेर इव जायते विद्ययासौ गिरीशः स्यात् सुरेषु त्रिदशेश्वरः वदान्यतां विधि साक्षात् लावण्यान्मदनोपमः महादेवान् वशे कुर्याद्भूतान्यपि वशे नयेत् विपर्ययं च जगतां कुर्याद्बन्धं दिवौकसां लोकानां रञ्जनं कुर्यान्नारीणामपि मन्मथं पूज्यते जगति मध्ये लोकानुग्रहकृद्भवेत् तस्य वाग्जायते वेत्ता भूतभव्यभवञ्जुषां यद्यदिच्छति तत्सर्वं करस्थं चैव पश्यति हरिभक्तस्तु भगवल्लीलां पश्यति सर्वशः निजदोषान् परगुणान् हरिदासे महात्मनां दैन्यप्रीतिं समाप्नोति गुरुभक्तिं च विन्दति तत्कृतार्थ एव स्यान्निश्चैव्य स्यान्महात्मनां हस्तौ पादौ च प्रक्षाल्य शुचिः शुद्धात्मवासनः जितेन्द्रियो वाग्यतश्च पूर्वास्य श्वासने स्थितः आचम्य प्राणानायम्य कृतरक्ष पठेत्ततः ध्यायन् भगवतो रूपं वाञ्छितार्थफलप्रदं हृदयं गोपिकानाथो भालं मे जगदीश्वरः श्रीकृष्णो मे शिखां पातु कवचं पातु गोपतिः नेत्रे पातु दधद्वेत्रमस्त्रं वेणुधरो हरिः मूर्ध्वादिकण्ठपर्यन्तं श्रीकृष्ण सर्वदावतु कण्ठादिमध्यपर्यन्तं श्रीगोविन्दोऽपि रक्षतु श्रीगोपीजनकान्तस्तु पायान्मध्यादिपादतः श्रीमन्मुकुन्दचरणौ शरणं मेषु सर्वतः श्रीकृष्णशरणं मेस्तु बाल्ये बालस्वरूपधृक् गोविन्दशरणं मेस्तु तारुण्ये तरुणीप्रियः
केशवः शरणं मेस्तु वार्धक्ये वृद्धवन्दितः आपन्नं गोकुलाधीशप्रपन्नं गिरिधारणः विपन्नं नन्दनन्दो मां सदा व्रजपुरन्दरः दिने कालिन्दिनीकान्तः रात्रौ श्रीराधिकेश्वरः सन्ध्यासु सन्धिवेलासु श्रीमच्चन्द्रावलीप्रियः अग्रतो मे जगन्नाथः पृष्ठतो बदरीपतिः पार्श्वतो द्वारकानाथो रङ्गनाथस्तथा हरिः इति श्रीशाण्डिल्यसंहितायां पञ्चमे भक्तिखण्डे एकोनविंशोऽध्याये श्रीदिव्यपुरुषोत्तमकवचं सम्पूर्णम्। ॐ नमो भगवते वासुदेवाय। चिदंशं विभुं निर्मलं निर्विकल्पं निरीहं निराकारमोङ्कारगम्यं गुणातीतमव्यक्तमेकं तुरीयं परं ब्रह्मयं वेद तस्मै नमस्ते। विशुद्धं शिवं शान्तमाद्यन्तशून्यं जगज्जीवनं ज्योतिरानन्दरूपम् अदिग्देशकालव्यवच्छेदनीयं त्रयीवक्तियं वेद तस्मै नमस्ते। महायोगपीठे परिभ्राजमाने धरण्यादितत्त्वात्मके शक्तियुक्ते गुणाहस्करे वह्निबिम्बार्धमध्ये समासीनमोङ्कर्निकेष्टाक्षराब्जे समानोदितानेकसूरेन्दुकोटि प्रभापूरतुल्यद्युतिन्दुर्निरीक्षं न शीतं न चोष्णं सुवर्णावदात् प्रसन्नं सदानन्दसंवित्स्वरूपं सुनासापुटं सुन्दरभ्रूललाटं किरीटोचिताकुञ्चितस्निग्धकेशं स्फुरत्पुण्डरीकाभिरामायताक्षं समुत्फुल्लरत्नप्रसूनावतंसं लसत्कुण्डलामृष्टगण्डस्थलान्तं जपारागचोराधरं चारुहासं अलीव्याकुलामूलिमन्दारमालं महोरस्फुरत्कौस्तुभोदारहारं सुरत्नाङ्गदैरन्वितं बाहुदण्डैश्चतुर्भिश्चलत्कङ्कणालङ्कृताग्रै उदारोदरालङ्कृतं पीतवस्त्रं पदद्वन्द्वनिर्धूतपद्माभिरामं स्वभक्तेषु सन्दर्शिताकारमेवं सदा भावयन् सन्निरुद्धेन्द्रियाश्व दुरापं नरो याति संसारपारं परस्मै परेभ्योऽपि तस्मै नमस्ते। श्रियाशात् कुम्भद्युतिस्निग्धकान्त्या धरण्या च दुर्वादलश्यामलाङ्ग्या कलत्रद्वयेनामुनातोषिताय त्रिलोकीग्रहस्थाय विष्णो नमस्ते। शरीरं कलत्रं सुतं बन्धुवर्गं वयस्यं धनं सद्मभृत्यं भुवं च समस्तं परित्यज्य कष्टमेको गमिष्यामि दुःखेन दूरं किलाहं जरेयं पिशाचीव हाजीवतो मे वसामक्तिरक्तं च मांसं बलं च अहो देवसीदामि दीनानुकम्पिन् किमद्यापि हन्त त्वयोदासितव्यं कफव्याहतोष्णोल्बनश्वासवेगव्यथा विस्फुरत्सर्वमर्मास्थिबन्धां विचिन्त्याहमत्यामसङ्ख्यामवास्थां बिभेमि प्रभो किं करोमि प्रसीद लपन्नच्युतानन्तगोविन्द विष्णो मुरारे हरे नाथ नारायणेति यथानुस्मरिष्यामि भक्त्या भवन्तं
तथा मे दयाशीलदेव प्रसीद भुजङ्गप्रयातं पठेद्यस्तु भक्त्या समाधाय चित्ते भवन्तं मुरारे समोहं विहायाशु युष्मत्प्रसादात् समाश्रित्य योगं व्रजत्यच्युतं त्वाम् इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतकृतौ श्रीविष्णुभुजङ्गप्रयातस्तोत्रं सम्पूर्णम्।